श्रीवत्सचिन्नमिष्ट्रेभ्यो नमः भुक्तिमदीमहे यदुक्तयत्रयी कण्ठे यान्ति मङ्गलसूत्रताम् स्वस्तिश्चीर्दिशतादशेषजगतां सर्गोपसर्गस्थितिः स्वर्गं दुर्गतिमापवर्गिकपदं सर्वं च कुर्वन् हरिः यस्यावीक्षमुखं तदिङ्गितपराधीनो विदत्ते किलं क्रीडेयं खलु नान्यथास्य रसधा स्यादैकरस्यात्तया स्वस्तिश्चीर्दिशतादशेषजगतां सर्गोपसर्गस्थितिः स्वर्गं दुर्गतिमापवर्गिकपदं सर्वं च कुर्वन् हरिः यस्यावीक्षमुखं तदिङ्गितपराधीनो विधत्तेऽखिलं क्रीडेयं खलु नान्यथास्य रसधा स्यादैकरस्यात्तया ये श्रीर्देवी समस्तलोकजननी त्वां स्तोतुमीहामहे युक्तां भावय भारतीं प्रगुणय प्रेम प्रधानां धियं भक्तिं भन्दय नन्दयाश्रितमिमं दासं जनं तावकं लक्ष्यं लक्ष्मीकटाक्षवीचि विसृतेः ते स्यामचामी वयं स्तोत्रं नाम किमामनन्ति कवयः यद्यन्यधीयान् गुणान् अन्यत्र त्वसतोधिरोऽप्यपनितिः सातर्हि वन्द्यात्वयि सम्यक् सत्यगुणाभिवर्णनमथो ब्रूयुःखतं तादृशी वाग्वाचस्पतिनापि शक्यरचना त्वत्सद्गुणार्णो निदौ ये वाचां मनसां च दुर्ग्रहतया ख्याता गुणास्तावकाः तानेव प्रतिसाम्बुजिग्वमुदिता ऐमामिका भारती आस्यं तत्तु न मन्महेन हि चकोर्येकाखिलां चन्द्रिकां नालं पातुमिति प्रगृह्यरसनाम् आसीत सत्यां त्रिषी क्षोधीयानपि दुष्टबुद्धिरपि निःस्नेहोऽप्यनीहोऽपि ते कीर्तिं देवि लिहन्नहं न च बिभेम यज्ञो न जिग्रेमि च दुष्येत् सा तु न तावता न हि शुना लीढापि भागीरथी दुष्येच्छ्वापि न लज्जते न च बिभेत्यार्तिस्तुषां येच्छुनः ऐश्वर्यं महदेव वाल्पमत वा दृश्येत पुंसां हि यत् तल्लक्ष्म्या समुदीक्षणात्तव यतः सार्वत्रिकं वर्तते तेनैतेन न विस्मयेमहि जगन्नाथोऽपि नारायणः धन्यं मन्यत ईक्षणात्तव यतः स्वात्मानमात्मेश्वरः ऐश्वर्यं यदशेष पुंसि यदिदं सौन्दर्यलावञ्जयोः रूपं यच्च हि मङ्गलं किमपि यल्लोके सदित्युच्यते तत्सर्वं त्वदधीनमेव यदतः श्रीरित्यभेदेन वा यद्वा श्रीमदितीदृशेन वचसा देवि प्रथामश्नुते देवि त्वन्महिमावदीर्ण हरिणा नापि त्वया ज्ञायते यद्यप्येवमतापि नैव युवयोः सर्वज्ञता हीयते यन्नास्त्येव तदज्ञतामनुगुणां सर्वज्ञताया विदुः व्योमाम्भोजमिदन्तया किल विदन् भ्रान्तोऽयमित्युच्यते लोके वनस्पतिबृहस्पतितारतम्यम् यस्या प्रसादपरिणाममुदाहरन्ति सा भारती भगवती तु यदीयदासी तां देवदेवमहिषीं
श्रियमाश्रयामः यस्याकटाक्षमृदुवीक्षणदीक्षणेन सद्यस्समुल्लसितपल्लवमुल्ललास विश्वं विपर्ययस्समुत्तविपर्ययं प्राक् तां देवदेवमहिषीं श्रियमाश्रयामः यस्याकटाक्षवीक्षाक्षणलक्षं लक्षिता महेशास्युः श्रीरङ्गराजमहिषी सा मामपि वीक्षतां लक्ष्मीः यस्याकटाक्षवीक्षाक्षणलक्षं लक्षिता महेशास्युः श्रीरङ्गराजमहिषी सा मामपि वीक्षतां लक्ष्मीः अर्वाञ्चो यत्पदसरसिजद्वन्द्वमाश्रित्य पूर्वे मूर्ध्ना यस्यान्वयमुपगता देशिका मुक्तिमापुः सोऽयं रामानुजमुनिरपि स्वीयमुक्तिं करस्तां यत्सम्बन्धादमनुतकतं वर्ण्यते कूरणातः अर्वाञ्चो यत्पदसरसिजद्वन्द्वमाश्रित्य पूर्वे मूर्ध्ना यस्यान्वयमुपगता देशिका मुक्तिमापुः सोऽयं रामानुजमुनिरपि स्वीयमुक्तिं करस्तां यत्सम्बन्धादमनुतकतं वर्ण्यते कूरणातः श्रीवत्सचिन्नमिष्ट्रेभ्यो नमभुक्तिमदीमहे यदुक्तयस्त्रयी कण्ठे यान्ति मङ्गलसूत्रताम्।